श्री आद्यास्तोत्रं ब्रह्मोवाचा शृणुवत्स प्रवक्ष्यामि आद्यास्तोत्रं महाफलम् यः पठेत् सततम् भक्त्या स एव विष्णुवल्लभा मृत्युर्व्याधिभयं तस्य नास्ति किञ्चित् कलौ युगे अपुत्रा लभते पुत्रं त्रिपक्षं श्रवणं यदि द्वौ मासौ बन्धनान्मुक्ति विप्रवक्त्रात् श्रुतं यदि मृतवत्सा जीववत्सा षण्मासं श्रवणं यदि नौकायां सङ्कटे युद्धे पठनाग्जयमवाप्नुयात् लिखित्वा स्थापयोद्गेहे नाग्निचौरभयं क्वचित् राजस्थाने जयी नित्यं प्रसन्ना सर्वदेवता ॐ ह्रीं ब्रह्माणि ब्रह्मलोके च वैकुण्ठे सर्वमङ्गला इन्द्राणि अमरावत्यामम्बिका वरुणालये यमालये कालरूपा कुबेरभवने शुभा महानन्दाग्निकोणे च वायव्या मृगवाहिनी नैऋत्यां रक्तदन्ता च ऐशान्यं शूलधारिणी पाताळे वैष्णवीरूपा सिंहले देवमोहिनी सुरसा च मणिद्वीपे लङ्कायां भद्रकालिका रामेश्वरी सेतुबन्धे विमला पुरुषोत्तमे विरजा व्रौढ्रदेशे च कामाक्ष्या नीलपर्वते कालिका वङ्गदेशे च अयोध्यायां महेश्वरी वारण्णास्यामन्नपूर्णा गयाक्षेत्रे गयेश्वरी कुरुक्षेत्रे भद्रकाली व्रजे परा द्वारकायां महामाया मथुरायां महेश्वरी क्षुधा सर्वभूतानां वेलात्वं सागरस्य च नवमी शुक्लपक्षस्य कृष्णस्यैकादशी परा दक्षशादुहिता देवी दक्षयज्ञविनाशिनी रामस्य जानकी त्वं हि रावणध्वंसकारिणी चण्डमुण्डवदे देवी रक्तबीजविनाशिनी निशुम्बशुम्बमथिनी मतुकैठबातिनी विष्णुभक्तिप्रदा दुर्गा सुखदा मोक्षदा सदा आद्यस्तवमिमम् पुण्यम् यः पठेत् सततं नरः सर्वज्वरभयम् न स्यात् सर्वव्याधिविनाशनम् कोटितीर्थफलम् तस्या लभते संशयः जया मे चाग्रतः पातु विजया पातु पृष्ठतः नारायणी शीर्षदेशे सर्वाङ्गे सिंहवाहिनी शिवदूती उग्रचण्डा प्रत्यङ्गे परमेश्वरी विशालाक्षि महामाया कौमारी शङ्खिणी शिवा चक्रिणी जयदात्री च रणमत्तारणप्रिया काली च भद्रकाली महोदरी नारसिंही च वाराही सिद्धिदात्री सुखप्रदा भयङ्करी महारौद्री महाभयविनाशिनी इति श्रीब्रह्मायमले ब्रह्मनारदसंवादे श्री, ब्रह्मा श्री आद्यास्तोत्रम्